ॐ श्रीकनकधारास्तोत्रम् अङ्गहरे पुलकभूषणमाश्रयन्ती भृगाङ्गनैव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिर्पाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः। मुग्धा मुहुर्विदधति वदनैर्मुरारैः प्रेमत्रप्पाप्रणहितानि गतागतानि मालादृशोर्मधुकरविमहोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः। विश्वामरेन्द्रपदविभ्रमदानदक्षमानन्द हेतुरधिकं मधुविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्ध मिन्दोवरोदरसहोदरमिन्दिरायः। आमीलिताक्षमधिगम्य मुदा मुकुन्दमानन्दकन्द मनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्म नेत्रं भूत्ये भवेन् मम भुजङ्गरायाङ्गनायाः। बाह्यान्तरे मधुजितः श्रितकौस्तुभैया हारावलीव हरिनीलमयी विभाते कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणभावहतु मे कमलाललायाः। कालाम्बुदालिलति तोरसि कैटभारेर्धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीय मूर्तिभद्राणि मे दिशतु भार्गवनन्दनायाः। प्राप्तं पदं प्रथमतः किल यत्प्रभावान् माङ्गल्यभाजे मधुमायनि मन्मथेन मध्यापतेत दिह्मन्थरमीक्षणार्ध मन्दालसं च मकरालयकन्यकायाः। दध्यात् दयानुपवनो द्रविणाम्बुधारां स्निभ किञ्चन विहङ्गशिशौ विशष्ण दुष्कर्म धर्ममपनीय चिराय दूरम् नारायणप्रणयनी नयनाम्बुवाः। इष्टाविशिष्टमतयोऽपि यथा ययार्द्रदृष्टया त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहूष्टकमलोदरदीप्तिरिष्टां पुष्टिकृपीष्ट मम पुष्करविष्टरायाः। गीर्देवतैति गरुडध्वजभामिनीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै। सुस्त्रै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै। सत्यै नमोऽस्तु शतपात्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै। नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै। नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै। सम्पत्कराणि सकलेन्द्रियनन्दानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वदन्दनानि दुरिताहरणाद्यतानि मामेव मातर्निशं कलयन्तु नान्यम्। यत्कटाक्षसमुपासना विधिः
सेवकस्य कलार्थसम्पदः सन्तनोति वचनाङ्गमानसंस्तत्त्वाम् मुरारिहृदयेश्वरीं भजे। सरसिजनिलये सरोजहस्ते धवलमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम्। दग्धिस्तिमिः कनकुम्भमुखाव सृष्टिस्वरवाहिनी विमलचारुजलप्लुताङ्गीम् प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीम्। कमले कमलाक्षवल्लभे त्वं करुणापूरतरां गतैर्पाणङ्गैः अवलोकय माम किञ्चनानां प्रथमं पात्रमकृत्रिमं दयाया। स्तुवन्ति ये स्तुतिभिर्भूमिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमाम्। गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते बुधभावितायाः। ॐ श्रीकनकधारास्तोत्रम्। अङ्गहरे पुलकभूषणमाश्रयन्ती भृगाङ्गनैव मुकुलाभरणं तमालम्। अङ्गीकृताखिलविभूतिर्पाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः। मुग्धा मुहुर्विदधति वदनैर्मुरारैः प्रेमत्रप्पाप्रणहितानि गतागतानि। मालादृशोर्मधुकरविमहोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः। विश्वामरेन्द्रपदविभ्रमदानदक्षमानन्द हेतुरधिकं मधुविद्विषोऽपि। ईशन्निषीदतु मयि क्षणमीक्षणार्ध मिन्दोवरोदरसहोदरमिन्दिरायः। आमीलिताक्षमधिगम्य मुदा मुकुन्दमानन्दकन्द मनिमेषमनङ्गतन्त्रम्। आकेकरस्थितकनीनिकपक्ष्म नेत्रं भूत्ये भवेन् मम भुजङ्गरायाङ्गनायाः। बाह्यान्तरे मधुजितः श्रितकौस्तुभैया हारावलीव हरिनीलमयी विभाते। कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणभावहतु मे कमलाललायाः। कालाम्बुदालिलतितोरसि कैटभारेर्धाराधरे स्फुरति या तडिदङ्गनेव। मातुः समस्तजगतां महनीय मूर्तिभद्राणि मे दिशतु भार्गवनन्दनायाः। प्राप्तं पदं प्रथमतः किल यत्प्रभावान् माङ्गल्यभाजे मधुमायनि मन्मथेन। मध्यापतेत दिह्मन्थरमीक्षणार्ध मन्दालसं च मकरालयकन्यकायाः। दध्यात् दयानुपवनो द्रविणाम्बुधारां स्निभ किञ्चन विहङ्गशिशौ विशष्ण। दुष्कर्मधर्ममपनीय चिराय दूरम् नारायणप्रणयनी नयनाम्बुवाः। इष्टाविशिष्टमतयोऽपि यथा ययार्द्रदृष्टया त्रिविष्टपपदं सुलभं लभन्ते। दृष्टिः प्रहूष्टकमलोदरदीप्तिरिष्टां पुष्टिकृपीष्ट मम पुष्करविष्टरायाः।
गीर्देवतैति गरुडध्वजभामिनीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै सुस्त्रै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपात्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वदन्दनानि दुरिताहरणाद्यतानि मामेव मातर्निशं कलयन्तु नान्यम् यत्कटाक्षसमुपासना विधिः सेवकस्य कलार्थसम्पदः सन्तनोति वचनाङ्गमानसंस्तत्त्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरिप्रसीद मह्यम् दग्धिस्तिमिः कनकुम्भमुखाव सृष्टिस्वरवाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरां गतैर्पाणङ्गैः अवलोकय माम किञ्चनानां प्रथमं पात्रमकृत्रिमं दयाया स्तुवन्ति ये स्तुतिभिर्भूमिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते बुधभावितायाः। ॐ श्रीकनकधारास्तोत्रम् अङ्गहरे पुलकभूषणमाश्रयन्ती भृगाङ्गनैव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिर्पाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदनैर्मुरारैः प्रेमत्रप्पाप्रणहितानि गतागतानि मालादृशोर्मधुकरविमहोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपदविभ्रमदानदक्षमानन्द हेतुरधिकं मधुविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्ध मिन्दोवरोदरसहोदरमिन्दिरायः आमीलिताक्षमधिगम्य मुदा मुकुन्दमानन्दकन्द मनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्म नेत्रं भूत्ये भवेन्मम भुजङ्गरायाङ्गनायाः बाह्यान्तरे मधुजितः श्रितकौस्तुभैया हारावलीव हरिनीलमयी विभाते
कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणभावहतु मे कमलाललायाः कालाम्बुदालिलतितोरसि कैटभारेर्धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीय मूर्तिभद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः किल यत्प्रभावान् माङ्गल्यभाजे मधुमायनि मन्मथेन मध्यापतेत दिह्मन्थरमीक्षणार्ध मन्दालसं च मकरालयकन्यकायाः दध्यात् दयानुपवनो द्रविणाम्बुधारां स्निभकिञ्चन विहङ्गशिशौ विशष्ण दुष्कर्मधर्ममपनीय चिराय दूरम् नारायणप्रणयनी नयनाम्बुवाः इष्टाविशिष्टमतयोऽपि यथा ययार्द्रदृष्टया त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहूष्टकमलोदरदीप्तिरिष्टां पुष्टिकृपीष्ट मम पुष्करविष्टरायाः गीर्देवतैति गरुडध्वजभामिनीति साकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै सुस्त्रै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै सत्यै नमोऽस्तु शतपात्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वदन्दनानि दुरिताहरणाद्यतानि मामेव मातर्निशं कलयन्तु नान्यम् यत्कटाक्षसमुपासना विधिः सेवकस्य कलार्थसम्पदः सन्तनोति वचनाङ्गमानसंस्तत्त्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम् दग्धिस्तिमिः कनकुम्भमुखाव सृष्टिस्वरवाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरां गतैर्पाणङ्गैः अवलोकय माम किञ्चनानां प्रथमं पात्रमकृत्रिमं दयाया स्तुवन्ति ये स्तुतिभिर्भूमिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते बुधभावितायाः। ॐ श्रीकनकधारास्तोत्रम् अंगहरे पुलकभूषणमाश्रयन्ती
भृगाङ्गनैव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिर्पाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः। मुग्धा मुहुर्विदधति वदनैर्मुरारैः प्रेमत्रप्पाप्रणहितानि गतागतानि मालादृशोर्मधुकरविमहोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः। विश्वामरेन्द्रपदविभ्रमदानदक्षमानन्द हेतुरधिकं मधुविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्ध मिन्दोवरोदरसहोदरमिन्दिरायः। आमीलिताक्षमधिगम्य मुदा मुकुन्दमानन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्म नेत्रं भूत्ये भवेन् मम भुजङ्गरायाङ्गनायाः। बाह्यान्तरे मधुजितः श्रितकौस्तुभैया हारावलीव हरिनीलमयी विभाते कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणभावहतु मे कमलाललायाः। कालाम्बुदालिलतितोरसि कैटभारेर्धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीय मूर्तिभद्राणि मे दिशतु भार्गवनन्दनायाः। प्राप्तं पदं प्रथमतः किल यत्प्रभावान् माङ्गल्यभाजे मधुमायनि मन्मथेन मध्यापतेत दिह्मन्थरमीक्षणार्ध मन्दालसं च मकरालयकन्यकायाः। दध्यात् दयानुपवनो द्रविणाम्बुधारां स्निभ किञ्चन विहङ्गशिशौ विशष्ण दुष्कर्मधर्ममपनीय चिराय दूरम् नारायणप्रणयनी नयनाम्बुवाः। इष्टाविशिष्टमतयोऽपि यथा ययार्द्रदृष्टया त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहूष्टकमलोदरदीप्तिरिष्टां पुष्टिकृपीष्ट मम पुष्करविष्टरायाः। गीर्देवतैति गरुडध्वजभामिनीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै। सुस्त्रै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै। सत्यै नमोऽस्तु शतपात्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै। नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै। नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै। सम्पत्कराणि सकलेन्द्रियनन्दानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वदन्दनानि दुरिताहरणाद्यतानि मामेव मातर्निशं कलयन्तु नान्यम्। यत्कटाक्षसमुपासना विधिः सेवकस्य कलार्थसम्पदः सन्तनोति वचनाङ्गमानसंस्तत्त्वां मुरारिहृदयेश्वरीं भजे।
सरसिजनिलये सरोजहस्ते धवलमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम् दग्धिस्तिमिः कनकुम्भमुखाव सृष्टिस्वरवाहिनी विमलचारुजलप्लुताङ्गीम् प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीम् कमले कमलाक्षवल्लभे त्वं करुणापूरतरां गतैर्पाणङ्गैः अवलोकय माम किञ्चनानां प्रथमं पात्रमकृत्रिमं दयाया स्तुवन्ति ये स्तुतिभिर्भूमिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते बुधभावितायाः। ॐ श्रीकनकधारास्तोत्रम् अङ्गहरे पुलकभूषणमाश्रयन्ती भृगाङ्गनैव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिर्पाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदनैर्मुरारैः प्रेमत्रप्पाप्रणहितानि गतागतानि मालादृशोर्मधुकरविमहोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपदविभ्रमदानदक्षमानन्द हेतुरधिकं मधुविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्ध मिन्दोवरोदरसहोदरमिन्दिरायः आमीलिताक्षमधिगम्य मुदा मुकुन्दमानन्दकन्द मनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्म नेत्रं भूत्ये भवेन् मम भुजङ्गरायाङ्गनायाः बाह्यान्तरे मधुजितः श्रितकौस्तुभैया हारावलीव हरिनीलमयी विभाते कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणभावहतु मे कमलाललायाः कालाम्बुदालिलतितोरसि कैटभारेर्धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीय मूर्तिभद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः किल यत्प्रभावान् माङ्गल्यभाजे मधुमायनि मन्मथेन मध्यापतेत दिहमन्थरमीक्षणार्ध मन्दालसं च मकरालयकन्यकायाः दध्यात् दयानुपवनो द्रविणाम्बुधारां स्निभ किञ्चन विहङ्ग शिशौ विशष्ण दुष्कर्म धर्ममपनीय चिराय दूरम् नारायण प्रणयनी नयनाम्बुवाः इष्टाविशिष्टमतयोऽपि यथा ययार्द्रदृष्टया त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहूष्टकमलोदरदीप्तिरिष्टां पुष्टिकृपीष्ट मम पुष्करविष्टरायाः गीर्देवतैति गरुडध्वजभामिनीति साकम्भरीति शशिशेखरवल्लभेति
सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै सुस्त्रै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपात्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वदन्दनानि दुरिताहरणाद्यतानि मामेव मातर्निशं कलयन्तु नान्यम् यत्कटाक्षसमुपासना विधिः सेवकस्य कलार्थसम्पदः सन्तनोति वचनाङ्गमानसंस्तत्त्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम् दग्धिस्तिमिः कनकुम्भमुखाव सृष्टिस्वरवाहिनी विमलचारुजलप्लुताङ्गीम् प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीम् कमले कमलाक्षवल्लभे त्वं करुणापूरतरां गतैर्पाणङ्गैः अवलोकय माम किञ्चनानां प्रथमं पात्रमकृत्रिमं दयाया स्तुवन्ति ये स्तुतिभिर्भूमिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमाम् गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते बुधभावितायाः।